देवादिदेव ऋषभनाथ भगवान की जय। स्वयं भुवा भूतहितेन भूतले समञ्जसज्ञान विभूतिचक्षुषा विराजितं येन विधुन्वतातमः क्षपाकरेणेव गुणोत्करैः करैः प्रजापतिर्यः प्रथमं जिजीविषुः शशास कृष्यादिषु कर्मसु प्रजाः प्रबुद्धतत्त्वः पुनरद्भुतोदयो ममत्वतो निर्विविदे वेदाम्बरः विहाय यः सागरवारिवाससं वधूमिवेमां वसुधां वधूं सतीम् मुमुक्षुरिक्ष्वाकुकुलादिरात्मवान् प्रभुः प्रभव्राजसहिष्णुरच्युतः स्वदोषमूलं स्वसमाधितेजसा निनाय यो निरदयभस्मसात्क्रियां जगादतत्त्वं जगतेऽर्थिनेञ्जसा बभूव च ब्रह्मपदामृतेश्वरः स विश्वचक्षुर्वृषभोर्चितः सतां समग्रविद्यात्मवपुर्निरञ्जनः पुनातु चेतो मम नाभिनन्दनो जिनोजितक्षुल्लकवादिशासनः ॐ ह्रीं अरहं श्रीवृषभनाञ्जनेन्द्राय नमो नमः। यस्य प्रभावात् त्रिदिवच्युतस्य क्रीडास्वपीक्षिवमुखारविन्दः अजेयशक्तिर्भुवि बन्धुवर्गश्चकार नामाजित इत्यवन्ध्यम् अद्यापि यस्याजितशासनस्य सतां प्रणेतुः प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके यः प्रादुरासीत् प्रभुशक्तिभूम्ना भव्याशयालीनकलङ्कशान्त्यै महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान् येन प्रणीतं प्रथुधर्मतीर्थं ज्येष्ठं जनाः प्राप्य जयन्ति दुःखं गाङ्गं हृदं चन्दनपङ्कशीतं गजप्रवेका इव घरं तप्तः स ब्रह्मनिष्ठः सममित्रशत्रुर्विद्याविनिर्वान्तकाषाय दोषः लब्धात्मलक्ष्मी रजितो जितात्मा जेन श्रियं मे भगवान् विदत्ताम्। ॐ ह्रीं अरहं श्रीअजिताञ्जनेन्द्राय नमो नमः। त्वं शम्भवः सम्भवतर्षरोगैः सन्तप्यमानस्य जनस्य लोके आसीरिहाकस्मिक एव वैद्यो यथा नाथ रुजां प्रशान्त्यै अनित्यमत्राडमहं क्रियाभिः प्रसक्तमिथ्याध्यवसाय दोषम् इदं जगज्जन्मजरान्तकार्तं निरञ्जनां शान्तिमजीगमस्त्वं शतहृदोन्मेषचलं हि सौख्यं तृष्णामयाप्यायनमात्रहेतुः तृष्णाभिवृद्धेश्च तपत्यजस्रं तापस्तदायासयतीत्यवादिः बन्धश्च मोक्षश्च तयोश्च हेतु बद्धश्च मुक्तश्च फलं च मुक्तेः स्याद्वादिनो नाथ तवैव युक्तं नैकान्तदृष्टेस्त्वमतोऽसि साष्टा शक्रोऽप्यशक्तस्तव पुण्यकीर्तेः स्तुत्यां प्रवृत्तः किमु मादृशोऽज्ञः तथापि भक्त्या स्तुतपादपद्मो ममार्यदेयाः शिवतातिमुच्चैः। ॐ ह्रीं अरहं श्रीशम्भवनाञ्जनेन्द्राय नमो नमः। गुणाभिनन्दादभिनन्दनो भवान्
दयावधूं क्षान्तिसखी मशिश्रियत् समाधितन्त्रस्तदुपोपपत्तये त्वयेन नैर्ग्रन्थ्यगुणेन चायुजत् अचेतने तत्कृतबन्धजेऽपि च ममेदमित्याभिनिवेशकग्रहात् प्रभङ्गुरे स्थावरनिश्चयेन च शतं जगत्तत्त्वमजिग्रहद् भवान् क्षुधादिदुःखप्रतिकारतस्थितिर्न चेन्द्रियार्थप्रभवाल्पसौख्यतः ततो गुणो नास्ति च देहदेहिनो रीतीदमित्थं भगवान् व्यजिज्ञपत् जनोतिलोलोप्यनुबन्धदोषतो भयादकारेष्विह न प्रवर्तते इहाप्यमुत्राप्यनुबन्धदोषवित् कथं सुखे संसजतीति चाब्रवीत् स चानुबन्धोऽस्य जनस्य तापकृत् तृषोऽभिवृद्धिः सुखतो न च स्थितिः इति प्रभो लोकहितं यतो मतं ततो भवानेव गतिः सतां मतः। ॐ ह्रीं अरहं श्री अभिनन्दनार्जुनेन्द्राय नमो नमः। अन्वर्थसंज्ञः सुमतिर्मुनिस्त्वं स्वयं मतं येन सुयोक्तिनीतं यतश्च शेषेषु मतेषु नास्ति सर्वक्रियाकारकतत्त्वसिद्धि अनेकमेकं च तदेव तत्त्वं भेदान्वयज्ञानमिदं हि सत्यं म्रसोपचारोऽन्यतरस्य लोपे तच्छेषलोपोऽपि ततोऽनुपाख्यम् सतः कथञ्चित् तदसत्त्वशक्तिः खेनास्ति पुष्पं तरुषु प्रसिद्धं सर्वस्वभावच्युतमप्रमाणं स्ववाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वथा नित्यमुदेत्यपैति न च क्रियाकारकमत्र योक्तं नैवासतो जन्मसतो न नाशो दीपस्तमः पुद्गलभावतोऽस्ति विधिर्निषेधश्च कथञ्च दिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणीतिः सुमतेस्तवेयं मते प्रवेकस्तुवतोऽस्तु नाथ मते प्रवेकस्तुवतोऽस्तु नाथ। ॐ ह्रीं अरहं श्री सुमतिनार्जुनेन्द्राय नमो नमः। पद्मप्रभः पद्मपलाशलेश्यः पद्मालया लिङ्गिति चारुमूर्तिः बभौ भवान् भव्यपयोरुहाणां पद्माकराळामिव पद्मबन्धुः बभार पद्मां च सरस्वतीं च भवान् पुरस्तात् प्रतिमुक्तिलक्ष्म्याः सरस्वतीमेव समग्रशोभां सर्वज्ञलक्ष्मीं ज्वलितां विमुक्तः शरीररश्मिप्रसरः प्रभोस्ते बालार्करश्मिच्छविरालिलेप नरामराकीर्णसभां प्रभावत् शैलस्य पद्माभमणेः श्वसानुम् नभस्थलं पल्लवयन्निवत्वं सहस्रपत्राम्बुजगर्भचारैः पादाम्बुजैः पातितमारदर्पो भूमौ प्रजानां विजहर्थभूत्यै गुणाम्बुधेर्विप्रुषमप्यजस्रं नाखण्डलस्तोतुमलं तवर्षेः प्रागेव माद्रिक्किमुतातिभक्तिर्मां बालमालापयतीदमित्थम्। ॐ ह्रीं अरहं श्रीपद्मप्रभजनेन्द्राय नमो नमः।
स्वास्थ्यं यदात्यन्तिकमेष पुंसां स्वार्थो न भोगः परिभङ्गुरात्मा त्रिशोऽनुसङ्गान्न च तापशान्तिरितीदमाख्यत् भगवान् सुपार्श्वः अजङ्गमं जङ्गमनेययन्त्रं यथा तथा जीवधृतं शरीरम् बीभत्सुपूतिक्षयितापकं च स्नेहो वृथात्रेति हितं त्वमाख्यः अलङ्घ्यशक्तिर्भवितव्यतेयं हेतुद्वयाविष्कृतकार्यलिङ्गा अनीश्वरो जन्तुरहं क्रियार्थः संहत्य कार्येष्विति साध्ववादिः बिभेति मृत्योर्न ततोऽस्ति मोक्षो नित्यं शिवं वाञ्छति नास्य लाभः तथापि बालो भयकामवश्यो वृथा स्वयं तप्यत इत्यवादिः सर्वस्य तत्त्वस्य भवान् प्रमाता मातेव बालस्य हितानुशास्ता गुणावलोकस्य जनस्य नेता मयापि भक्त्या परिणूयसेद्य ॐ ह्रीं अरहं श्रीशुपार्श्वनाजिनेन्द्राय नमो नमः। चन्द्रप्रभं चन्द्रमरीचिगौरं चन्द्रं द्वितीयं जगतीव कान्तं वन्देऽभिवन्द्यं महतां ऋषीन्द्रं जिनं जितस्वान्तकषायबन्धं यस्याङ्गलक्ष्मी परिवेशभिन्नं तमस्तमोरेरिव रश्मिभिन्नं ननाशबाह्यं बहुमानसं च ध्यानप्रदीपातिशयेन भिन्नं स्वपक्षसौस्थेत्यमदावलिप्ता वाक्सिंहनादैर्विमदा बभूवुः प्रवादिनो यस्य मदार्द्रगण्डा गजा यथा केसरिणो निनादैः यः सर्वलोके परमेष्ठितायाः पदं बभूवाद्भुतकर्म तेजाः अनन्तधामाक्षरविश्वचक्षुः समन्तदुःखक्षयशासनश्च सचन्द्रमा भव्यकुमुद्वतीनां विपन्नदोषाभ्रकलङ्कलेपः व्याकोशवाङ्न्यायमयूखमालः पूयात्पवित्रो भगवान् मनो मे। ॐ ह्रीं अरहं श्रीचन्द्रप्रभजनेन्द्राय नमो नमः। एकान्तदृष्टिप्रतिषेधितत्त्वं प्रमाणसिद्धं तदतत्स्वभावं त्वया प्रणीतं सुविधे स्वधाम्ना नैतत्समालीडपदं त्वदन्यैः तदेव च स्यान्न तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित् नात्यन्तमन्यत्वमनन्यता च विधिर्निषेधस्य च शून्यदोषात् नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धे न तद्विरुद्धं बहिरन्तरङ्ग निमित्तनैमेत्तिकयोगतस्ते अनेकमेकं च पदस्य वाच्यं वृक्षा इति प्रत्ययवत् प्रकृत्या आकाङ्क्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवादः गुणप्रधानार्थमिदं हि वाक्यं जिनस्य ते तद्विषितामपथ्यं ततोऽभिवन्द्यं जगदीश्वराणां ममापि साधोस्तव पादपद्मम्। ॐ ह्रीं अरहं श्री
सुविधिना जिनेन्द्राय नमो नमः। न शीतलाश्चन्दनचन्द्ररश्मयो न गाङ्घमम्भो न च हारयष्टयः यथा मुनेस्ते नघवाक्यरश्मयः शमाम्बुगरभा शिशिरा विपश्चिताम् सुखाभिलाषा नलदाहमूर्छितम् मनो निजं ज्ञानमया मृताम्बुभिः व्यधिद्यपस्त्वं विशदाहमोहितं यथा विषक्मन्त्रगुणैः स्वविग्रहम् स्वजीविते कामसुखे च तृष्णया दिवाश्रमार्ता निशिशेरते प्रजाः त्वमार्यनक्तं दिवमप्रमत्तवा न जागरेवात्मविशुद्धवर्त्मनि अपत्यवित्तोत्तरलोकतृष्णया तपस्विनः केचन कर्म कुर्वते भवान् पुनर्जन्मजरा जिहासया त्रयीं प्रवृत्तिं समधिरवारुढ त्वमुत्तमज्योतिरजः क्व निर्वृतः क्व ते परे बुद्धिलबोद्धवक्षता ततः स्वनिःश्रेयसभावनापरैर्बुधप्रवैकैर्जिनशीतलेड्यसे ॐ ह्रीं अरहं श्री शीतलाञ्जनेन्द्राय नमो नमः। श्रेयांजनः श्रेयसि वर्त्मनि माः श्रेयः प्रजाशासदजेयवाक्यः भवांश्चकासे भुवनत्रयेऽस्मिन् नेको यथावीतघनो विवस्वान् विधिर्विसक्तप्रतिषेधरूपः प्रमाणमत्रान्यतरत्प्रधानम् गुणोपरो मोक्षनियामहेतुर्नयः सदृष्टान्तसमर्थनस्ते विवक्षितो मोक्ष इतिष्यतेऽन्यो गुणो विवक्षो न निरात्मकस्ते तथारिमित्रानुभयादिशक्तिर्द्वयावधिः कार्यकरं हि वस्तु दृष्टान्तसिद्धावुभयोर्विवादे साध्यं प्रसिद्ध्येन्न तु तादृगस्ति यत्सर्वथैकान्तनियामि द्रष्टुं त्वदीयदृष्टिर्विभवत्यशेषे एकान्तदृष्टि प्रतिषेधसिद्धिर्न्याये सुभिर्मोहरिपुं निरस्य अशेष्म कैवल्यविभूतिसम्राट् ततस्त्वमर्हन्नसि मेस्तवार्ह ॐ ह्रीं अरहं श्री श्रेयोनाथजिनेन्द्राय नमो नमः। शिवासु पूज्योऽभ्युदयक्रियासु त्वं वासु पूज्यस्त्रिदशेन्द्रपूज्यः मयापि पूज्योऽल्पधिया मुनीन्द्र दीपार्चसाकिं तपनो न पूज्यः न पूजयार्थस्त्वयि वीतरागे न निन्दयानाथ विवान्तवैरे तथापि ते पुण्यगुणस्मृतिर्नः पुनातु चित्तं दुरिताञ्जनेभ्यः पूज्यं जिनं त्वार्चयतो जनस्य सावद्यलेशो बहुपुण्यराशौ दोषाय नालं कणिकाविशस्य न दूषिकाशीतशिवाम्बुराशौ यदवस्तु बाह्यं गुणदोषसूतेर्
निमित्तमभ्यन्तरमूलहेतो अध्यात्मवृत्तस्य तदङ्गभूतमभ्यन्तरं केवलमप्यलं ते बाह्येतरोपाधिसमग्रतेयं कार्येषु ते द्रव्यगतः स्वभावः नैवान्यथा मोक्षविधिश्च पुंसाम् तेनाभिवन्द्यस्त्वमृषिर्बुधानाम् ॐ ह्रीं अरहं श्री वासुपूज्य जिनेन्द्राय नमो नमः। य एव नित्यक्षणिकादयो नया मिथोनपेक्षा स्वपरप्रणाशिनः त एव तत्त्वं विमलस्य ते मुनेः परस्परेक्षाः स्वपरोपकारिणः यथैकशः कारकमर्थसिद्धये समीक्ष्य शेषं स्वसहायकारकम् तथैव सामान्यविशेषमात्रिका नयास्तवेष्टा गुणमुख्यकल्पतः परस्परेक्षान्वयभेदलिङ्गतः प्रसिद्धसामान्यविशेषयोस्तव समग्रतास्ति स्वपरावभासकम् यथा प्रमाणं भुवि बुद्धिलक्षणं विशेष्यवाच्यस्य विशेषणं वचो यतो विशेष्यं विनियम्यते च यत् तयोश्च सामान्यमतिप्रसज्यते विवक्षितात् स्यादिति तेऽन्यवर्जनं नयास्तव स्यात्पदसत्यलाञ्छिता रसोपविद्धा इव लोहधातवः भवन्त्यभिप्रेतगुणा यतस्ततो भवन्तमार्याः प्रणता हितैषिणः। ॐ ह्रीं अरहं श्री विमलनाथ जिनेन्द्राय नमो नमः। अनन्तदोषाशय विग्रहो ग्रहो विसङ्गवान्मोहमयश्चिरं हृदि यतो जितस्तत्त्वरुचौ प्रसीदता त्वया ततो भूर्भगवानन्तजित् कसाय नाम्नां दूषितां प्रमाथिना मशेषयन्नाम भवानशेषवित् विशोषणं मन्मथ दुर्मदामयम् समाधिवैसज्यगुणैर्व्यलीनयत् परिश्रमाम्बुरभयवीचिमालिनी त्वया स्वतृष्णा सरिदार्यशोषिता असङ्गघरमार्कगभस्तितेजसा परं ततो निर्वृतिधाम तावकम् सोहृत्त्वयि श्रीसुभगत्वमश्नुते द्विषंस्त्वयि प्रत्ययवत् प्रलीयते भवानुदासीनतमस्तयोरपि प्रभो परं चित्रमिदं तवेहितं त्वमीदृशस्तादृश इत्ययं मम प्रलापलेशोऽल्पमतेर्महामुने अशेषमाहात्म्यमनीरयन्नपि शिवाय संस्पर्श एवामृताम्बुधे। ॐ ह्रीं अरहं श्री अनन्तनाथ जिनेन्द्राय नमो नमः। धर्मतीर्थमनघं प्रवर्तयन् धर्म एत्यनुमतः सतां भवान् कर्मकक्षमदहत्तपोऽग्निभिः शर्म शाश्वतमवाप शङ्करः देवमानवनिकाय सत्तमयी रेजिसे परिव्रतो व्रतो बोधैः तारका परिव्रतोऽति पुष्कलो व्योमनीव शशलाञ्छनो मलः प्रातिहार्यविभवैः परिष्कृतो देहतोऽपि विरतो भवानभूत् मोक्षमार्गमशिसन् नरामरान् नापि शासनफलैः सणातुरः कायवाक्यमनसां प्रवृत्तयो न भवंस्तव मुनिश्चिकीर्षया न समीक्ष्य भवतः प्रवृत्तयो
धीरतावकमचिन्त्यमीहितम् मानुषीं प्रकृतिमव्यतीतवान् देवता स्वपि च देवता यतः तेन नाथ परमासि देवता श्रेयसे जिनव्रसप्रसीद नः। ॐ ह्रीं अरहं श्री धर्मराजनिन्द्राय नमो नमः। विधाय रक्षां परतः प्रजानां राजा चिरं यो प्रतिमप्रतापः व्यधात् पुरस्तात् स्वत एव शान्तिर् मुनिर्दयामूर्तिरिवाघशान्तिं चक्रेण यः शत्रुभयङ्करेण जित्वा नृपः सर्वनरेन्द्रचक्रम् समाधिचक्रेण पुनर्जिगाय महोदयो दुर्जयमोहचक्रम् राजश्रिया राजसुराजसिंहो रराजयो राजसुभोगतन्त्रः आर्हन्त्यलक्ष्म्या पुनरात्मतन्त्रो देवासुरोदारसभेरराज यस्मिन्नभूद्राजनिराजचक्रम् मुनौ दयादिधितिधर्मचक्रम् पूज्ये मुहुः प्राञ्जलिदेवचक्रम् ध्यानोन्मुखे ध्वंसीकृतान्तचक्रम् स्वदोषशान्त्या विहितात्मशान्तिः शान्तेर्विधाता शरणं गतानां भूयाद्भवक्लेशभयोपशान्त्यै शान्तिर्जिनो मे भगवान् शरण्यः। ॐ ह्रीं अरहं श्री शान्तिनाथजिनेन्द्राय नमो नमः। कुन्थो प्रवृत्त्यखिलसत्त्वदयैकतानः कुन्थुर्जिनो ज्वरजरामरणोपशान्त्यै त्वं धर्मचक्रमिह वर्तयसि स्म भूत्यै भूत्वा पुराक्षितिपतीश्वरचक्रपाणिः तृष्णार्चिषः परिदहन्ति न शान्तिरासा मिष्टेन्द्रियार्थविभवैः परिवृद्धिरेव स्थित्यैव कायपरितापहरं निमित्तमित्यात्मवान् विषयसौख्यपराङ्मुखो वयं तपः परमदुश्चरमाचरन्स्त्वमाध्यात्मिकस्य तपसः परिवृङ्गणार्थं ध्यानं निरस्य कलुषद्वयमुत्तरेऽस्मिन् ध्यानद्वये वव्रतिशेतिशयोपपन्ने हुत्वा स्वकर्मकटुकप्रकृतिश्च तस्रो रत्नत्रयातिशयतेजसि जातवीर्यः बभ्राजिषे सकलवेदविधेर्विनेता व्यभ्रे यथा वियति दीप्तरुचिर्विवस्वान् यस्मान्मुनीन्द्र तव लोकपितामहाद्या विद्या विभूतिकणिकामपि नाप्नुवन्ति तस्माद्भवन्तमजमप्रतिमेयमार्याः स्तुत्यं स्तुवन्ति सुधियः स्वहितैकतानः। ॐ ह्रीं अरहं श्रीकुन्तुनाथजिनेन्द्राय नमो नमः। गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्वकथास्तुतिः आनन्त्यात्ते गुणा वक्तुमशक्यास्त्वयि सा कथम् तथापि ते मुनीन्द्रस्य यतो नामापि कीर्तितम्
पुनाति पुण्यकीर्तेर्नस्ततो ब्रूयाम किंचन। लक्ष्मीविभव सर्वस्वं मुमुक्षोश्चक्रलाञ्छनम् साम्राज्यं सार्वभौमं ते जरत्रणमिवाभवत्। तव रूपस्य सौन्दर्यं दृष्ट्वा तृप्तिमनापिवान्। द्व्यक्षशक्रः सहस्राक्षो बभूव बहुविस्मयः। मोहरूपो रिपुः पापः कषायभटसाधनः। दृष्टिसम्पदुपेक्षास्त्रैस्त्वया धीरपराजितः। कन्दर्पस्योद्धरो दर्पस्त्रैलोक्यविजयार्जितः। रेपयामास तं धीरे त्वयि प्रतिहतोदयः। आयत्यां च तदा त्वे च दुःखयोनिरदुरुत्तरा। तृष्णा नदी त्वयोत्तीर्णा विद्यानावा विविक्तया। अन्तकः क्रन्दको नृणां जन्मज्वरसखः सदा। त्वामन्तकान्तकं प्राप्य व्यावृत्तः कामकारतः। भूषावेशायुधत्यागी विद्यादमदया परम्। रूपमेव तवाचष्टे धीरदोषविनिग्रहम्। समन्ततोऽङ्गभासां ते परिवेशेण भूयसा। तमोबायमपाकीर्ण मध्यात्मं ध्यानतेजसा। सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदयः। कं न कुर्यात् प्रणम्रं ते सत्त्वं नाथ सचेतनम्। तव वागमृतं श्रीमत् सर्वभाषास्वभावकम्। प्रीडयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि। अनेकान्तात्मदृष्टिस्ते सति शून्यो विपर्ययः। ततः सर्वं रसोक्तं स्यात् तदयुक्तं स्वघातितः। ये परस्खलितोन्निद्राः स्वदोषेभनिमीलिनः। तपस्विनस्ते किं कुर्युरपात्रं त्वन्मतश्रियः। ते तं स्वघातिनं दोषं शमीकर्तुमनीश्वराः। त्वद्विषः स्वहनो बालास्तत्त्वा वक्तव्यतां श्रिताः। सदेकनित्यवक्तव्यास्तद्विपक्षाश्च येन याः। सर्वथेति प्रदुष्यन्ति पुष्यन्ति स्यादितीहते। सर्वथा नियमत्यागी यथा दृष्टमपेक्षकः। स्याच्छब्दस्तावके न्याये नान्येषामात्मविद्विषाम्। अनेकान्तोऽप्यनेकान्तः प्रमाणनयसाधनः। अनेकान्तः प्रमाणात्ते तदेकान्तोऽर्पितान्नयात्। इति निरुपमयुक्तशासनः प्रियहितयोगगुणानुशासनः। अरजिनदमतीर्थनायकस्त्वमेव सतां प्रतिबोधनायकः। मतिगुणविभवानुरूपतस्त्वयि वरदागमदृष्टिरूपतः। गुणकृशमपि किञ्चनोदितं मम भवताद्दुरितासनोदितम्। ॐ ह्रीं अरहं श्री अरनाञ्जनेन्द्राय नमो नमः। यस्य महर्षेः सकलपदार्थ प्रत्यवबोधः समजनि साक्षात्। सामरमर्त्यं जगदपि सर्वं प्राञ्जलिभूत्वा प्रणपति ते स्म। यस्य च मूर्तिः
कनकमयीव स्वस्फुरदाभाकृतपरिवेश वागपि तत्त्वं कथयतु कामा स्यात्पदपूर्वा रमयति साधु यस्य पुरस्ताद्विगलितमाना न प्रतितीर्थ्या भुवि विवदन्ते भूरपि रम्या प्रतिपदमासीज्जातविकोशाम्बुजमृदुहासा यस्य समन्ताज्जिनशिशिरांशुः शिष्यकसाधुग्रहविवभूभूत् तीर्थमपि स्वं जननसमुद्रत्रासितसत्त्वोत्तरणपथोग्रम् यस्य च शुक्लं परमतपोऽग्निर्ध्यानमनन्तं दुरितमदाक्षीत् तं जिनसिंहं कृतकरणीयं मल्लिमशल्यं शरणमितोऽस्मि। ओम ह्रीं अरहं श्री मल्लिनाथ जिनेन्द्राय नमो नमः। अधिगत मुनि सुव्रत स्थितिर्मुनिवृषभो मुनिसुव्रतो नगः मुनिपरिषदि निरभवौ भवा नुडुपरिषत्परिवीत सोमवत् परिणतशिखिकण्ठरागया कृतमदनिग्रह विग्रहाभया तव जिन तपसः प्रसूतया ग्रहपरिवेशरुचेव शोभितम् शशिरुचि शुचि शुक्ललोहितं सुरभितरं विरजो निजं वपुः तव शिवमतिविस्मयं यते यदपि च वाङ्मनसीयमीहितं स्थितिजनननिरोधलक्षणं चरमचरं च जगत्प्रतिक्षणम् इति जिन सकलज्ञलाञ्छनं वचनमिदं वदतां वरस्य ते दुरितमलकलङ्कमष्टकं निरुपमयोगबलेन निर्दहन् अभवदभव सौख्यवान् भवान् भवतु ममापि भवोपशान्तये। ओम ह्रीमरहं श्रीमुनिसुव्रतनाथ जिनेन्द्राय नमो नमः। स्तुतिः स्तोतुः साधो कुशलपरिणामाय सतदा भवेन्मा वा स्तुत्यः फलमपि तदस्तस्य च सतः किमेवं स्वाधीन्या जगति सुलभे श्रायसपथे त्वया न त्वां विद्वान् सततमभिपूज्यं नमिजिनम् त्वया धीमन ब्रह्म प्रणिधिमनसा जन्मनिगलं समूलमनिरभिन्नं त्वमसि विदुषां मोक्षपदवी त्वयि ज्ञानज्योतिर्विभवकिरणैर्भाति भगवन् न भुवन खद्योता इव शुचिरवावन्यमतयः विधेयं वार्यं चानुभयमुभयं मे श्रमपि तद् विशेष हि प्रत्येकं नियमविषयैश्चापरिमितैः सदान्योन्यापेक्षैः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनय विवक्षेतरवशात् अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्त्यडुरपि च यत्राश्रमविधौ ततस्तसिद्ध्यर्थं परमकरुणो ग्रन्थमुभयं भवानेवात्याक्षीन् न च विकृतिवेशोपधिरतः वपुर्भूषावेश व्यवधिरहितं शान्तकरणं यतस्ते सञ्चष्टे स्मरशरविषातङ्कविजयम् विना भीमहिशस्त्रै हृदयहृदयामर्षविलयम् ततस्त्वं निरमोह शरणमसि नः शान्तिनिलयः। ॐ ह्रीं अरहं श्री नमिनाथ जिनेन्द्राय नमो नमः। भगवान् ऋषिः परमयोगदहनहुतकल्मषेन्धनः
ज्ञानविपुलकिरणैः सकलं प्रतिबोध्य बुद्धकमलाय तीक्ष्णः। हरिवंशकेतुरनवद्यविनयदमतीर्थनायकः शीलजलधिरभवो विभवस्त्वमरिष्टनेमिजिनकुञ्जरोजरः। त्रिदशेन्द्रमौलिमणिरत्नकिरणविसरोपचुम्बितम् पादयुगलममलं भवतो विकसत्कुशेशयदलारुढोदरम्। नखचन्द्ररश्मिकवचातिरुचिरशिखराङ्गुलिस्थलम् स्वार्थनियतमनसः सुधियः प्रणमन्ति मन्त्रमुखरामहर्षय। द्युतिमद्रथाङ्गरविबिम्बकिरणजटिलांशुमण्डलः नीलजलदजलराशिवपुः सह बन्धुभिर्गरुडकेतुरीश्वरः। हलभ्रच्यते स्वजनभक्तिमुदितहृदयौ जनेश्वरौ धर्मविनयरसिकौ सुतरां चरणारविन्दयुगलं प्रणेमतुः। ककुदम्भुवः खचरयोऽसि दूषितशिखरैरलङ्कृतः मेघपटलपरिवीततटस्तव लक्षणानि लिखितानि वज्रिणा। वहतीति तीर्थमृषभिश्च सततमभिगम्य तेद्य च प्रीतिविततहृदयैः परितो भ्रशमूर्जयन्त इति विश्रुतोऽचलः। बहिरन्तरप्युभयथा च करणमविघाति नार्थकृत् नाथयुगपदखिलं च सदा त्वमिदं तलामलकवद्विवेदितः। अत एव ते बुधनतस्य चरितगुणमद्भुतोदयम् न्यायविहितमवधार्य जिने त्वयि सुप्रसन्नमनसः स्थिता वयम्। ॐ ह्रीं अरहं श्री अरिष्टनेमिनाजिनेन्द्राय नमो नमः। तमालनीलैः सधनुस्तडिद्गुणैः प्रकीर्णभीमा शनिवायुवृष्टिभिः बलाहकैर्वैरिवशैरुपद्रुतो महामनायो न च चालयो गतः। बृहत्फणामण्डलमण्डपेनयम् स्फुरत्तडित्पिङ्गरुचोपसर्गिणम् जुगूहनागोधरणोधराधरम् विरागसन्ध्या तडिदम्बुदो यथा स्वयोगनिस्त्रिंशनिशातधारया निशात्ययो दुर्जयमोहविद्विषम् अवापदारन्त्यमचिन्त्यमद्भुतम् त्रिलोकपूजातिशयास्पदं पदम्। यमीश्वरं वीक्ष्य विधूतकल्मषं तपोधनास्तेऽपि तथा बुभूषवः। वनौकसः स्वश्रमवन्ध्यबुद्धयः शमोपदेशं शरणं प्रपेदिरे। ससत्यविद्या तपसां प्रणायकः समग्रधीरुग्रकुलाम्बुरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमिथ्यापथदृष्टिविभ्रमः। ॐ ह्रीं अरहं श्री पार्श्वनाथजिनेन्द्राय नमो नमः। कीर्त्या भुवि भासितया वीरत्वमगुणसमुच्छ्रया भासितया भासोडुसभासितया सोमिव व्योम्नि कुन्दशोभासितया तव जिनशासन विभवो जयति कलावपि गुणानुशासन विभवः। दोषकशासन विभवः स्तुवन्ति चैनं प्रभाकृशासन विभवः। अनवद्यः स्याद्वादस्तव दृष्टिष्टाविरोधतः स्याद्वादः इतरो न स्याद्वादो द्वितीयविरोधान्मुनीश्वराः स्याद्वादः। त्वमसि सुरासुरमहितो ग्रन्थिकसत्त्वाशयप्रणामामहितः लोकत्रयपरमहितो नावरणज्योतिरुज्ज्वलधामहितः।
सभ्यानामभिरुचितं दधासि गुणभूषणं श्रिया चारुचितं मग्नं स्वस्यां रुचितं जयसि च मृगलाञ्छनं स्वकान्त्या रुचितम् त्वं जिनगतमदमाय स्तव भावानां मुमुक्षुकामदमायः श्रेयान् श्रीमदमाय त्वया समादेशि सप्रयामदमायः गिरिभित्यवदानवतः श्रीमत इव दन्तिनः स्रवद्दानवतः तव समवादानवतो गतमूर्जितमपगतप्रमादानवतः बहुगुणसम्पदसकलं परमतमपि मधुरवचनविन्यासकलं नयभक्त्यवतंसकलं तव देवमतं समन्तभद्रं सकलं तव देवमतं समन्तभद्रं सकलम् ॐ ह्रीं अरहं श्री महावीर वर्धमान जिनेन्द्राय नमो नमः।